सम्यक्। वन्दे संस्कृति मातरम्। वन्दे संस्कृति मातरम्। संस्कृतस्य प्रसाराय। संस्कृतस्य प्रसाराय। नेजं सर्वं ददाम्यहम्। नेजं सर्वं ददामयम्। संस्कृतस्य प्रसाराय। संस्कृतस्य प्रसाराय। संस्कृतस्य संस्कृते मातरम्। संस्कृतस्य कृते जीवन्। संस्कृतस्य कृते जीवन्। संस्कृतस्य कृते यजन्। संस्कृतस्य कृते यजन्। आत्मनाम आहुतं मन्ये। आत्मनाम आहुतं मन्ये। वन्दे संस्कृते मातरम्। वन्दे संस्कृते मातरम्। संस्कृते मातरम्।